नमः उग्राय वीराय शारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तांडाय नमो नमः। हरिर्हरति पापानि दुष्टचित्तेरपि स्मृतः अनीचयापि संस्पृष्टो दहत्येव हि पावकः। स गंगा स गया सेतुः स काशी स च पुष्करम् जिह्वाग्रे वर्तते यस्य हरिरित्यक्षरद्वयम्। वाराणस्यां कुरुक्षेत्रे नैमिषारण्य एव च यत्कृतं तेन येनोक्तं हरिरित्यक्षरद्वयम्। पृथिव्यां यानि तीर्थानि पुण्यान्यायतनानि च तानि सर्वाण्यशेषानि हरिरित्यक्षरद्वयम्। गवां कोटिसहस्राणि हेमकन्यासहस्रकं दत्तं स्यात्तेन येनोक्तं हरिरित्यक्षरद्वयम्। ऋग्वेदतयजुर्वेद सामवेदोपतर्वणः अधीतस्तेन येनोक्तं हरिरित्यक्षरद्वयम्। अश्वमेधैर्महायज्ञे नरमेधे स्थितैव च इष्टं स्यात्तेन येनोक्तं हरिरित्यक्षरद्वयम्। प्राणपातेयं संसारव्याधिनाशनं दुःखात्यन्तपरित्राणं हरिरित्यक्षरद्वयम्। बद्धपरिकरस्तेन मोक्षाय गमनं प्रति सकृदुच्चारितं येन हरिरित्यक्षरद्वयम्। हर्याष्टकमिदं पुण्यं प्रातरुत्थाय यः पठेत् आयुष्यं बलमारोग्यं यशोवृद्धिश्रियावहम्। प्रह्लादेन कृतं स्तोत्रं दुःखसागरशोषणं यः पठेत् स नरो याति तद्विष्णो परमं पदम्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अतसी पुष्पसङ्काशं हारणौ पुरुषोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुम्। कुटिरालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलधरं कृष्णं वन्दे जगद्गुरुम्। कृष्णमन्दारगन्धसंयुक्तं चारुहास्यं चतुर्भुजं बर्हिपिञ्चावचूडाङ्गं कृष्णं वन्दे जगद्गुरुम्। उत्पुल्लपद्मपत्राक्षं नीलजीमूतसन्निभं यादवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुम्। रुक्मिणीकेलिसंयुक्तं पीताम्बरसुशोभितम् अवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुम्। गोपिकानां कुचद्वन्द्व कुङ्कुमाङ्कितवक्षसं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुम्। श्रीवत्साङ्कं महोरस्कं वनमाला विराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुम्। कृष्णाष्टकमिदं पुण्यं प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति। स्फुरत्सहस्रार्षिकातितीव्रं सदर्शनं भास्करकोटितुल्यं स्फुरद्दिशां प्राणविनाशविष्णोः चक्रं सदाहं शरणं प्रपद्ये। विष्णोर्मुखोतानिलपूरितस्य यस्य निर्विधानवदर्पान्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये। हिरण्मयीं मेरुसमानसारां कौमोदगीं देतुकुलेकान्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदं सदाहं शरणं प्रपद्ये। रक्षोऽसुराणां कठिनोग्रकण्ठाच्छेदकशरचोन्नतदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं कट्कं सदाहं शरणं प्रपद्ये। यज्ञाननादश्रवणात्सराणां क्षेत्रां निर्मुक्तभयानि सदेह भवन्ति रीत्याश्विनिबाणवृषिशारङ्गं सदाहं शरणं प्रपद्ये। इमं हरे पञ्चमहायुधानां स्तवं पठेत् द्योनिमिदं प्रभातेत् समस्तदिक्कानि भवानि सद्यः पापानि निनश्यन्ति सुखानि सन्ति। वनेरनिशत्रुजलाग्निमध्याय यदृच्छयपत्समहावेषु इदं पठेत् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः। देवदेव महादेव त्रिकालग्न महेश्वर करुणाकर देवेश भक्तानुग्रहकारक
अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। देवि साधुमहाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणात् भुक्तिमुक्तिदं राजवैश्याकरं दिव्यं गुह्यात् गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वरान्तानां निधीनां नित्यदायकं समस्तदेव संसेव्यम् अनिमाद्यष्टसिद्धितं किमत्र भुवनोक्तेन देवी प्रत्यक्षदायकं तव प्रीत्याद्य वक्ष्यामि समाहितमना शृणु। अष्टोत्तरशतस्यास्य महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी। वन्दे पद्माकरं प्रसन्नवदनां सौभाग्यतां भागिदाम् हस्ताभ्याम् अभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिस्सेवितां पार्श्वे पङ्कजशङ्खपद्मनिभिः युक्ता सदा शक्तिभिः सरसि च नयने सरोजहस्ते धवलधरां शुभगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां। वाचं पद्मालयां पद्मां सचय स्वाहां सदां सदां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां वृद्धिम् अनकां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रुमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां इन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं स्त्रीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदारङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रीं सौम्यां शुभप्रदां नृपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभं हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गा महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदचे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये त्रिकालं योजपेद्विद्वान् षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनां कृत्वा सर्वमाप्नोत्ययत्नतः देवी नाम सहस्रेषु पुण्यम् अष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः भृगुवारेषु तं धीमान् पठेद् वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतं येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः भुक्त्वा तु तुलान् भोगान् अन्ते सायुज्यमाप्नुयात् प्रातःकाले पठेन् नित्यं सर्वदुःखोपशान्तये ततो युद्धपरिश्रान्तं समरे चिन्तयासितं रावणं चाकृतो दृष्ट्वा युद्धाय समुपस्थितं देवतेषु समागम्य द्रष्टुमभ्यागतोरणम् उपगम्य ब्रवीद् रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरीन् वत्सः समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शुभं
सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धयमुत्तमम् रश्मिमन्तसमुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पातिकवस्तुभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रोदनदकालो यमः सोमो ह्यपाम्पतिः पितरो वसवस्साद्या ह्यश्विनो मरुतो मनुः वायुर्वह्निः प्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिदश्वसहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमरो मतनशम्भुः त्वष्टमार्ताण्डांशुमान् हिरण्यगर्भशिशिरः तापनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खशशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनवृष्टिरूपामित्रो विन्ध्यविधि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वमहातेज रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् आदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमे याद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः